नमो वरिन्दानं नमो सिद्धानं नमो ऐर्यानं नमो विज्जायानं नमो लोहे सब्बसावनं विश्वभञ्जनमो कारो सर्वभावनाशनो मङ्गलानं च सर्वेसिं परमम् अभयमङ्गलं धम्मो मङ्गलमुखितं अहिंसा संयमो दभो देवाभिधं नमं दन्ति च सुधम्मे सयामनो जहादुं वसपुपेषु भम्रवाविरसं नयपुपं किलामे शोभिने यप्पयं हेमे समनामुता जेलोये सन्ति साहुनो वियं गवापुपेषु दानपत्ये सनेरया वयं च वित्तिं लब्धामो नैको युवं मयि आगरे सूर्यं देवपुपेशुभं राजा मौकारसमाबुद्धा जय भवन्ति हरिश्रिया नानापिण्डरयादन्ता तेन उच्यन्ति साहुनो तिब्बेमि मङ्गलं भगवान् वीरो मङ्गलं गौतम प्रभु मङ्गलं स्थूलभद्राध्याय जैनधर्मोऽस्तु मङ्गलम् अंगुठ्ठयमृतवसे लब्धितना भंडार श्री गुरु गौतम समर्ये वांछित फलदातार उपसर्गा क्षयमंती छिद्यन्ते विघ्न वल्लय मन प्रसन्नता में पूज्यमाने जिनेश्वरे सर्वमंगल मंगल्यम सर्वकल्याण कारणम प्रधानम सर्वधर्मानां जैनम जयति शासनम विक्रम संवत 2081 अषाढ़ सुद एकम गुरुवार तारीख 26/6/2025 શરૂ થતો બેસતો મહિનો આપ સૌને આપની ધાર્મિક ભાવના પૂર્ણ કરનાર બનો અને આપની મનોકામના પૂર્ણ કરનાર બનો એ જ અમારા હૃદય કમળના મંગલ આશીર્વાદ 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 હેપી બેસતો મહિનો બોલો શ્રી સંભવનાથ ભગવાન કી જય બોલો પદ્માવતી માત કી જય બોલો આજ કે આનંદ કી જય।